आप सभी के बीच हम दिखाने जा रहे हैं सचंडी महायज्ञ गोढ़िया धाम में। आप सभी के बीच मिलते हैं, मिलाते हैं आप सभी के बीच में आचार्य मुकेश तिवारी जी से, जो अभी पूजा पंडाल में मंत्र को प्रस्तुत कर रहे हैं। चलिए मिलते हैं। शक्तिपीठाधीश्वरी जगज्जननी जगदम्बा दुर्गा जगदम्बे नमः। त्रिगुणात्मिकायै नमः। वस्त्रान्ते आचमनीयम् एक बार जल अर्पण करे। वस्त्रान्ते आचमनीयं जलं समर्पयामि। प्रभासते अम्बा परम्बा शक्तिपीठाधीश्वरी जगज्जननी जगदम्बा दुर्गा जगदम्बे नमः। वस्त्रान्ते आचमनीयं जलं समर्पयामि। सरस्वती संजीव जी। चन्दने हरियाणाय वां गन्धर्वाय बृहस्पतिः सोमो राजा अहं गन्धानुलेपनं समर्पयामि। भूर्वास्वश्री अम्बा परम्बा शक्तिपीठाधीश्वरे जगज्जननी जगदम्बा दुर्गा दिव्याय नमः। अक्षत अर्पण किया जाए। अम अक्षण विमंदत प्रियाय घनाय विभ्राल विषया मदे जानवेन्द्र हरे। अक्षता जात्रा श्रेष्ठ कुंकुम माता सुविधा माया निवेदिता भक्त्या गृहाणं परमेश्वरे अम्बा प्रियम्बा शक्तिपीठाधीश्वरे जगत जननी जगदम्बा दुर्गा दिव्यै नमः। अक्षतान स्वारितान मंगल्य प्रदान समर्पयामि। पुष्पं च पुष्पमालाम् अक्षदेः प्रतिमा दद्वां पुष्पवतेः प्रसवरेः अस्मा इव सजित्वरे पारैष्णवः। अमल्लादिरे सुगन्धेरे मल्लादिनि वै प्रभो माया हृदानि पुष्पाणि भोजार्था प्रतिगृहता। अहं पुष्पं च पुष्पमालाधीश्वरे जगत जननी जगदम्बा दुर्गा दिव्यै नमः। जगदम्बिकायै नमः। बिलपत्रे आदित्यवर्ण तपसाधिजातो वनस्पति त्वां वृथया त्वबिल्व तस्या फलानि तपसा नुदन्तु मायान्तराया च बाह्याय लक्ष्मी। त्रिदलं त्रिगुणाकारं त्रिनेत्रं चातिदायुधं त्रिजनं पापसंहारं बिल्लपत्रां भगवत्यार्पणम्। शक्तिपीठाधीश्वरी जगद्जननी जगदम्बा दुर्गा देवी नमः। बिल्वपत्रान् स्वारितान् मङ्गल्यप्रदान् समर्पयामि। शम्मी पत्रे यतो यतः। शम्मी पत्रान् स्वारितान् समर्पयामि। ब्रह्मा ब्रह्मा शक्तिपीठाधीश्वरी जगद्जननी जगदम्बा दुर्गा देवी नमः।